हरये नमः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नारायणं गुणैः सर्वैरुदीर्णं दोषवर्जितं ज्ञेयं गम्यं गुरुंश्चापि नत्वा सूत्रार्थ उच्यते। ओम जन्माद्यस्य यतः ओम जन्मादि तद्गुणसंविज्ञान बहुर्वीहिणा जन्मस्थिति भवादि बोध्यते। अत्र कस्मादारम्भो भवति? हम्म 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 हम्म। ओके। ततो अन्यत्र तद्गुणसंयोगात् भक्त एव राजाधिपते। स एव स्वाश्रितवात्सल्य नीरदिः तापत्रय विप्लुप्यमाणैः जीवैः निःश्रेयसाय जिज्ञास्यः। अतः परब्रह्माविदानः पुरुषोत्तमः एव जिज्ञासाकर्म भूतः। एतद् उक्तम् अस्माभिः। यतः तत्र तद्गुणांशयोगात् भाक्त एव राजाधिपतो इति अस्माभिः प्रतिपादितं। यथा राजसेवकमुद्दिश्य अथवा पुरोहितमुद्दिश्य अस्माभिः भवानेव राजा इति ब्रूमः, परन्तु तत्र राजशब्दस्य प्रयोगः गौणः अमुख्यवृत्त्या तत्र प्रयोगः कृतः। तदेव तद्वदेव जीवेपि ब्रह्मशब्दप्रयोगः गौणः। केचन गुणाः भगवति विद्यमानाः गुणाः जीवेपि वर्तन्ते इति दृष्ट्या जीवे ब्रह्मशब्दप्रयोगः कृतः। चैतन्यं, नित्यत्वं इत्यादि गुणाः जीवगताः भवन्ति इति दृष्ट्या जीवेपि ब्रह्मशब्दप्रयोगः कृतः। स एव स्वाश्रितवात्सल्यनीरदिः साक्षात् विष्णुः एव स्वाश्रितानां भक्तानां वात्सल्यनिधिर्भवति। वात्सल्यनीरदिः, नीरदिः इत्यस्य समुद्रः इत्यर्थः। वात्सल्यसमुद्रः कः? भगवान् विष्णुरेव। स एव तापत्रय विप्लुष्यमाणैः जीवैः निःश्रेयसाय जिज्ञास्यः। अतः जिज्ञास्यः कः भवति इति चेत् विष्णुरेव विजिज्ञास्यः सर्वकर्तागमोदितः इति उक्तम्। विष्णुरेव विजिज्ञास्यः। यतः तापत्रेण दन्दह्यमानैः जीवैः अयमेव विष्णुः प्रार्थ्यमानो भवति। अन्येषां यदि प्रार्थना क्रियते तर्हि तापत्रयात् बहिरागन्तुं नैव शक्यते। अतः तापत्रयेण दन्दह्यमानैः जीवैः निःश्रेयसाय जिज्ञास्यः प्रार्थनीयः कः भवति? भगवान् विष्णुरेव भवति। अतः इदानीं निःश्रेयसाय अस्माभिः जिज्ञास्योऽपि ब्रह्म, अर्थात् ब्रह्मशब्दस्य अर्थः विष्णुः इत्येव अर्थः। तदेव अत्र लिखितं भाष्ये। अतः परब्रह्माविदानः पुरुषोत्तमः एव जिज्ञासाकर्मभूतः। अतः ब्रह्मशब्दः मुख्यया वृत्त्या विष्णावेव वर्तते। स एव परब्रह्माविदानः, स एव पुरुषोत्तमः, स एव जिज्ञासाकर्मभूतः, स एव जिज्ञास्यः। अतः अस्माकं जिज्ञासा कर्मभूतः कः? विष्णुरेव। न चात्र गुणाध्यासो वक्तुं युक्तः। वस्तुतः वस्तुतः ब्रह्म ब्रह्म किमपि वर्तते ब्रह्मत्वप्रसङ्गात्
तदेव उच्यते। अन्यैः एवमुच्यते तन्न समीचीनम् इति दृष्ट्या एवं लिख्यते। अन्यैः किमुच्यते? तत्र पुरुषं न चात्र गुणाध्यासो वक्तुं युक्तः। नैव बृहन्तो ह्यस्मिन् गुणाः ब्रह्मा इति योगबलात् अस्माभिः किमुच्यते? बहूनां गुणानाम् आश्रयो भवति यद्वस्तु तदेव ब्रह्म भवति। अतः गुणपरिपूर्णत्वं ब्रह्मणः लक्षणं भवति। ब्रह्मणि एव गुणाः सन्ति इति चेत् तर्हि अद्वैतवादिभिः इयं शङ्का क्रियते। तत्रापि निर्गुणं ब्रह्म भवति, परन्तु तस्मिन्नेव ब्रह्मणि गुणानाम् आरोपः क्रियते। एवञ्च सगुणत्वम् अपि अङ्गीकृतं, ब्रह्मणः सगुणत्वम् अङ्गीकृतं, परन्तु तस्मिन् गुणाः सन्ति वा? न। अन्यत्र विद्यमानाः गुणाः अस्मिन् ब्रह्मणि आरोपिताः इति वदन्ति। अतः बृहन्तो ह्यस्मिन् गुणाः ब्रह्म इति श्रुतौ गुणाः वर्तन्ते इति यदुक्तं तत्र गुणानाम् अध्यासः एव उपवर्णितः, न पुनः परमार्थतया बहुगुणानाम् अयमाकरः इति नोच्यते इति न चात्र गुणाध्यासो वक्तुं युक्तः वस्तुतः ब्रह्मत्वप्रसङ्गात् इति तत्र लिखितम्। अर्थात् वस्तुतः बृहद्गुणयोगेन ब्रह्मत्वं श्रुत्या वर्णितं, यद्यपि अतः योगातु रूढिर्बलवती भवति, तथापि श्रुतौ एव यदि योगार्थः कथ्यते तर्हि तस्य प्राधान्यम् अङ्गीकरणीयम्, तस्य तात्पर्यम् अस्माभिः स्वीकरणीयम्। अपि च यत्र कुत्रापि तत्र समन्वयः भवेदेव। अतः श्रुत्युक्तर्थस्य योगार्थस्य श्रुतौ किमुक्तं? बृहन्तो ह्यस्मिन् गुणाः ब्रह्मा इति उक्तम्। एवञ्च बृहद्गुणयोगत्वं कुत्र वक्तुं शक्यते इदानीं? जीवे वा विष्णौ वा? विष्णौ तु वक्तुं शक्यते एव मुख्यवृत्त्या, परन्तु जीवे बहुगुणयोगत्वं वक्तुं न संभवति, असंभवात्। अतः जीवे बहुगुणानाम् आश्रयत्वं न संभवति, सर्वज्ञादिगुणाः जीवे न सन्ति। अतः श्रुत्युक्तस्य अर्थस्य का गतिः इति विचारः भवति। अतः किमुक्तं? तत्र आपाततः गुणाः वर्तन्ते इति कथ्यते इति तत्र गुणानाम् अध्यासः एव कथितः श्रुतौ इति वक्तव्यं, यद्यपि परन्तु श्रुतौ यद् उक्तं वर्तते तत्र वस्तुतः गुणानाम् आश्रयत्वम् उक्तं वा अथवा गुणाध्यासः उक्तं वा? श्रुतौ यदुच्यते मुख्यामुख्ययोः मुख्यः ग्रहणीयः इति न्यायः वर्तते। एवञ्च मुख्यतया सद्गुणयोगत्वम् एव अस्माभिः वक्तव्यं, न पुनः गुणानाम् अध्यासः अत्र उक्तः इति कथनं न भवति। हरि ओम्। हरि ओम्।
अतः गुण अध्यासः तत्र उक्तः इति कथमपि वक्तुं न शक्यते इति उक्तम्। हम्म, हम्म, हम्म। रूढिः योगापहारिणी इत्यादि न्यायः अत्र उपयोक्तुं न शक्यते। यतः रूढिर्भवति जीवे, रूढिः योगात् रूढिः बलीयसी भवति इत्यादिकमपि उच्यते। परन्तु लौकिकयोगः नैव उक्तः अत्र, किन्तु श्रुतौ एव बहुगुणयोगः बहुगुणाश्रयत्वं श्रुतौ एव उक्तम्। एवञ्च श्रुत्युक्तस्य योगार्थस्य तिरस्कारं कर्तुं न शक्यते। रूढिः कुत्र वर्तते? लौकिकरूढिः। एवञ्च लौकिकरूढिं स्वीकृत्य श्रुत्युक्तयोगस्य बाधकतनं न समीचीनं भवति। अतः श्रुत्युक्तयोगार्थस्य कुत्र वा समन्वयः? अपि च अयं प्रश्नः अवतरत्येव। एवं चेत् श्रुत्युक्तस्य योगार्थस्य समन्वयः कुत्र? एवं चेत् ब्रह्मणि न भवति चेत् कुत्र भवति? जीवे। जीवे भवति वा? जीवे असम्भवात्, न आद्रियते, न साद्रियते। अपि च अतः वस्तुतः तदेव उक्तं, वस्तुतः ब्रह्मत्व प्रसंगात्। यदि जीवः एव अत्र ब्रह्मशब्द अर्थः जीवः एव इति यद्युच्यते, तर्हि जीवस्यैव ब्रह्मत्व प्रसंगात्। यतः गुणयोगात् बहूनां गुणानां सत्वं, बहूनां गुणानाम् आश्रयः कः भवति? विष्णुरेव भवति। जीवस्य विष्णुत्व प्रसंगात् ब्रह्मत्व प्रसंगात् इत्युच्यते। अथ अनन्तरं पुनः तत्र जिज्ञासा इति उक्तं। जिज्ञासा च ज्ञानेच्छैव। जिज्ञासा इत्यस्य अर्थः कः इति विचार्यते। जिज्ञासा शब्दस्य ज्ञानेच्छा इत्यर्थः। ज्ञानं नाम किम्? ज्ञानं द्विविधं भवति, परोक्षज्ञानम् अपरोक्षज्ञानम् इति द्विविधम्। विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारम् इति स्फुटीभविष्यति। अत्र उच्यते परोक्षज्ञानम् अपरोक्षज्ञानम् इति ज्ञानं द्विविधं भवति। एतत् कथं ज्ञायते? अत्र कुतो वा परोक्षज्ञानम् अपरोक्षज्ञानम् इति द्वैविध्यम् उच्यते। जिज्ञासा इति शब्दो वर्तते। जिज्ञासा शब्दस्य अर्थः कः? ज्ञातुम् इच्छा। एवञ्च ज्ञानं प्रति इच्छा यदि भवति तर्हि जिज्ञासा इत्यर्थः। अतः अत्र उक्तं ज्ञानं वर्तते। किं परोक्षज्ञानविषयक इच्छा जिज्ञासा उत अपरोक्षज्ञानविषयक इच्छा जिज्ञासा इति प्रश्नः अत्र समापतितः। एतदपि सूचयति श्रुतिरेव विज्ञाय प्रज्ञां कुर्वीत इति श्रुतिर्वर्तते। विज्ञाय प्रज्ञां कुर्वीत इति श्रुतिर्वर्तते किल। अतः तत्र विज्ञाय इत्यस्य अर्थः कः? वेदात् सर्वं ज्ञात्वा अनन्तरं प्रज्ञां कुर्वीत, उपासनां कुर्वीत इत्यर्थः। एवञ्च प्रज्ञाशब्दस्य उपासनार्थकत्वं। विज्ञाय इत्यत्र ज्ञानमुक्तं। कीदृशं ज्ञानमुक्तं? वेदात् विज्ञाय अनन्तरम् उपासना समाश्रयणीया इति उक्तम्। एवञ्च अत्र वेदाध्ययनानन्तरं वेदार्थ अवगत्यनन्तरम् अस्माकं ब्रह्मविषयक विष्णुविषयकं यज्ञानं जायते तत् ज्ञानं परोक्षज्ञानं भवति।
तत् शाब्दबोधात्मकं ज्ञानम् एवञ्च प्रत्यक्षज्ञानम् इन्द्रियार्थसन्निकर्षजन्यं ज्ञानं यद्वर्तते तदपरोक्षज्ञानं भवति। अतः अस्माकम् इदानीं पुस्तकं दृष्ट्वा इदं पुस्तकम् इति ज्ञानं जायते। एतद् ज्ञानं कीदृशं ज्ञानं भवति? अपरोक्षज्ञानं भवति। परन्तु पुस्तकं वर्तते इति तत्र प्रकोष्ठे पुस्तकं वर्तते इति यः कोऽपि यदि वदति तेन च अस्माकं प्रकोष्ठे पुस्तकं वर्तते इति ज्ञानं जायते। परन्तु शब्दात् जायमानं ज्ञानं शाब्दज्ञानं भवति। तत्र तच्च ज्ञानं परोक्षज्ञानं भवति, न प्रत्यक्षज्ञानम्। एवञ्च विज्ञाय प्रज्ञां कुर्वीत इति श्रुतौ किमुक्तं? वेदात् ब्रह्मविषयकज्ञानं सम्पादनीयम् इत्युच्यते। ब्रह्मविषयकज्ञानं कीदृशं ज्ञानं भवति? अस्माकं परोक्षज्ञानं भवति। एवञ्च साक्षादेव अस्माकं भगवतः अपरोक्षज्ञानं न जायते, प्रथमतः परोक्षज्ञानं भवति। इदानीम् एतद् ब्रह्मसूत्राणाम् अध्ययनम् अध्यापनम् अस्माभिः क्रियते। इदानीम् अनेन किं भवति? ब्रह्मसूत्राणां तात्पर्यं कुत्र वर्तते? अत्र पुस्तके किम् उच्यते इति यत् ज्ञानं जायते, ब्रह्मविषयकं ज्ञानं यज्जायते तत् ज्ञानं परोक्षज्ञानं शाब्दज्ञानं भवति। अनेन ज्ञानेन उपासनां कर्तुं शक्यते अस्माभिः। तादृश उपासनां विधाय अस्माकं भगवतः श्रीकृष्णस्य विष्णोः स एव विष्णुरेव ब्रह्म भवति। तादृशब्रह्मणः अपरोक्षज्ञानं जायते। ओम तदधिगमात् उत्तरपूर्वाघयोः अश्लेष विनाशौ तद्व्यपदेशात् इति सूत्रं वर्तते। तदधिगमः भगवतः अपरोक्षज्ञानं भवेत्। अपरोक्षज्ञानेनैव अस्माकं पूर्वसञ्चितकर्मणां नाशो भवति, उत्तरकर्मणां अश्लेषः भवति इति तत्र उच्यते। एवञ्च अपरोक्षज्ञानं जायते। अपरोक्षज्ञानार्थं पूर्वं परोक्षज्ञानम् आवश्यकम्। अतएव अत्र विकल्पकृतः भाष्ये ज्ञानञ्च अपरोक्षापरोक्षरूपं द्विविधं विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः। तत्र परमेव प्रापकं पूर्वं तु तत्र द्वारं। तत्र परं यत् अपरोक्षज्ञानं वर्तते तत् प्राप्तुं योग्यं भवति अस्माकं। तदर्थं ब्रह्मजिज्ञासा कर्तव्या इति उक्तम्। परमेव प्रापकं पूर्वं तु तत्र द्वारम्। एवञ्च वेदात् यत् ज्ञानं जायते परोक्षज्ञानं, परोक्षज्ञानम् आवश्यकं वा न वा? आवश्यकमेव। कुतः? अपरोक्षज्ञानार्थं परोक्षज्ञानं द्वारं भवति। एवञ्च द्वारेण विना गृहस्य अन्तः प्रवेष्टुं न शक्यते। तद्वदिव वेदात् शास्त्राणाम् अध्ययनात् अस्माकं यत् ज्ञानम् उपजायते तज्ज्ञानं परोक्षज्ञानं भवति। परोक्षज्ञानेन उपासनां कर्तुं शक्यते। उपासनया किं भवति? तदेव तन्त्रसारे मध्वाचार्यैः उच्यते। आत्मावारे द्रष्टव्यः, श्रोतव्यो मन्तव्यो निधिध्यासितव्यः इत्युच्यते। आत्मावारे द्रष्टव्यः इति वर्तते। आत्मावारे द्रष्टव्यः इत्यस्य अर्थः कः? भगवतः विष्णोः अपरोक्षज्ञानं सम्पादनीयम् इत्युच्यते। अपरोक्षज्ञानस्य सम्पादनार्थं किं साधनम् अनुष्ठेयम् इति प्रश्ने श्रोतव्यो मन्तव्यो निधिध्यासितव्यः इति उक्तम्। प्रथमतः शास्त्राणां श्रवणमावश्यकं, कथनमावश्यकं, कीर्तनमावश्यकम्, अनन्तरं मननमावश्यकम्। यस्मिन् विषये अस्माकं शङ्का जायते, प्रश्नः सन्देहः जायते, तस्य प्रश्नस्य उत्तरम् अन्वेष्टुं ज्ञानिनां समागमः भवेत्।
पुनः पुनः विचार्य इदमित्तम् इति यद् तत्त्वज्ञानमस्माकं जायते तदेव मननं भवति। अज्ञस्य श्रवणं श्रेष्ठम् अयुक्तेर्मननं तथा ज्ञानं निश्चिततत्त्वस्य इति वर्तते। ध्यानं निश्चिततत्त्वस्य इति वर्तते। अतः यः अज्ञः भवति तस्य श्रवणं भवति प्रथमतः। अनन्तरं श्रवणं नाम केवलं श्रवणम् इति नार्थः। श्रवणं कथनं कीर्तनम् इत्यादिकं सर्वमपि। अनन्तरं मननं भवति। मननं नाम किं? मनसि एव आलोचनम् इति नार्थः। मननं नाम ज्ञानिनां समागमेन ज्ञानिनां सम्पर्कं विधाय सम्पाद्य तत्र या शङ्का अस्माकं मनसि उद्गता वर्तते तस्याः शङ्कायाः उत्तरं स्वीकरणीयं। तदर्थं चर्चा भवति। बहु चर्चानन्तरम् इदमित्तम् इति तत्त्वनिर्णयः जायते। मननेन अस्माकं तत्त्वस्य विनिर्णयः भवति। अनन्तरं किं भवति? आत्मा वा अरे द्रष्टव्य श्रोतव्यो मन्तव्यः अभूत्, मननमभूत्। मननानन्तरं निदिध्यासनं, निदिध्यासितव्यः इति वर्तते। निदिध्यासनं नाम किं? निदिध्यासनं नाम उपासना इति लिखितम्। तन्त्रसारसङ्ग्रहे उपासना इति लिख्यते आचार्यैः। उपासना नाम का? सा उपासना च द्विविधा शास्त्राभ्यासस्वरूपिणी ध्यानरूपा परा चैव इति लिखितम्। उपासना करणीया। उपासनार्थम् एतज्ज्ञानम् आवश्यकं भवति, परोक्षज्ञानम् आवश्यकं भवति। सा उपासना च द्विविधा शास्त्राभ्यासस्वरूपिणी ध्यानरूपा परा चैव तदङ्गं धारणादिकम् इति अनन्तरम् उच्यते। अतः उपासनार्थम् अस्माकम् उपासना नाम का इत्येव प्रश्नः। उपासना ध्यानम् उपासना इत्युच्यते। शास्त्राभ्यासस्वरूपं यद्वर्तते तदपि उपासना इत्युच्यते। निरन्तरशास्त्राणां पठनं पाठनं भवेत्, एतदेव उपासना इत्युच्यते। शास्त्राणां पठनं पाठनं निरन्तरं यत् क्रियते तेन अस्माकं भगवतः साक्षात्कारो भवति, अपरोक्षज्ञानं जायते इत्यपि उच्यते। अनन्तरं ध्यानं कर्तुं अत्यन्त पक्वभक्तिः अस्माकम् अनेन शास्त्राणाम् अध्ययन निरन्तर अध्ययनेन अध्यापनेन च अस्माकं भगवती पक्वभक्तिः पक्व अतिपक्वातिभक्तिर्जायते अस्माकं। तया भक्त्या भगवदपरोक्षज्ञानं भवति। भगवदपरोक्षज्ञानेन अस्माकं भगवतः प्रसादो भवति। अनेन प्रसादेन अस्माकं मोक्षः सिद्ध्यति इति कश्चन क्रमः वेदान्ते निरूपितो वर्तते। तदेव उच्यते। भगवदनुग्रहेणैव भगवतः ज्ञानं भवति, अनन्तरं प्रसादो भवति, अनन्तरं मोक्षमपि स एव प्रयच्छति इत्युच्यते। अतः अपरोक्षज्ञानसम्पादनार्थं परोक्षज्ञानं प्रथमतः आवश्यकं। यतः शास्त्राणाम् अभ्यासः अध्ययनम् अध्यापनादिकं कर्तुम् अथवा ध्यानं कर्तुम् अस्माकं तत्त्वस्य निश्चयः आवश्यकः। तत्त्वनिश्चयः कथं जायते? अकस्मादेव अस्माकं तत्त्वनिश्चयः कदापि न भवति, नावतरते अस्माकं मनसि। किन्तु निरन्तरवेदान्तानाम् अध्ययनेन वेदार्थस्य ज्ञानेन च अस्माकं परोक्षज्ञानं भवति। अनेन परोक्षज्ञानेन पुनः उपासनां कर्तुं शक्यते। एतदेव उच्यते, तदेव उक्तम् अत्रापि। एवञ्च विज्ञाय प्रज्ञां कुर्वीत इति वर्तते। वेदात् सर्वं विदित्वा प्रज्ञाम् उपासनां कुर्वीत इत्यर्थः। तत्र परमेव प्रापकम् इति उक्तं। परं नाम किं? विज्ञानं। पूर्वं ज्ञानं, तत्र विज्ञाने तत्र
तदेव उक्तम् एवञ्च ब्रह्मज्ञानार्थं वेदार्थज्ञानं द्वारं भवति तदेव उक्तं तत्र द्वारमिति स्फुटीभविष्यति इति तदेतदुक्त्वा पुनः उत्तरत्र किमुच्यते भाष्ये विज्ञानं ब्रह्म च इत्यादिकं तु जीवस्वरूप ज्ञानम् इह उपयोगी इति इहैव वक्ष्यते विज्ञानं ब्रह्म च इत्यादिकं तु जीवस्वरूप ज्ञानम् इह उपयोगी इति इहैव वक्ष्यते च इह ब्रह्मणे जीवेतरत्वप्रतिपादनात् तयोः अद्वैतं नाविमतम् ओम नेतरो अनुपपत्तेः ओम भेदव्यपदेशाच्च ओम मुक्तोपसृप्यव्यपदेशात् ओम आकाशो अर्थान्तरत्वादिव्यपदेशात् ओम ओम इति भेदमात्र साम्य लिंगाच्च सूत्रे मोक्षेपि तयोः द्वैतनिरूपणाच्च तदेव उच्यते एवञ्च अत्र किमुच्यते इति चेत् तत्र सूत्रकृता स्वयमेव सूत्रकृता एतत् सर्वम् उक्तम् इत्युच्यते अत्र विज्ञानं ब्रह्म च इत्यादिकं तु जीवस्वरूपज्ञानम् इह उपयोगी इति इहैव वक्ष्यते इति लिखितम् ब्रह्मः सकाशात् जीवः अन्यः एवं प्रतिपादनार्थं तत्र तत्र जीवब्रह्मणोः अद्वैतम् अभिमतं न भवति नेतरो अनुपपत्तेः न इतरः अनुपपत्तेः ओम भेदव्यपदेशात् ओम मुक्तोपसर्प्यं व्यपदेशात् ओम आकाशो अर्थान्तरत्वात् इत्यादि सूत्रेषु पुनः तत्र व्याख्यायां पुनः जीवस्य तथा ब्रह्मणः द्वैतत्वम् उक्तम् केवल शब्देनैव वेद्यत्वम् इत्यादिकं तत्र सुष्ठु प्रतिपादितं वर्तते अतः मोक्षावस्थायाम् अपि जीवब्रह्मणोः भेदः एव वर्तते अत्रापि भेदः एव वर्तते जीवब्रह्मणोः अभेदः कुत्रापि न भवति इत्यादिकम् उच्यते तत्र ब्रह्म अतः अत्र विशेषरूपेण एतदुच्यते इहोपयोगी इति एतत् सर्वम् उक्तं तत्र तत्र विज्ञाने तत्र इत्यस्य अर्थः कः इदानीम् अत्र विज्ञाय प्रज्ञां कुर्वीत इति श्रुतेः इति भाष्ये उक्तम् अनन्तरं तत्र परमेव प्रापकम् इति उक्तम् अर्थात् विज्ञाने पुनः परमेव प्रापकम् इत्यादिकम् उक्त्वा अत्र किं कुत्र वर्तते तत् तदेव उक्तम् विज्ञानं ब्रह्म च इत्यादिकं जीवस्वरूपज्ञानम् इह उपयोगी इति इह इव वक्ष्यते अत्र किम् उच्यते ब्रह्मणः सकाशात् जीवस्य भेदः वर्तते स तु अन्य एव
एवं प्रतिपादनार्थम् अस्माकम् अद्वैतम् अभिमतम् इति न वक्तव्यम्। अतः ब्रह्मणः ज्ञानम् अस्माकम् आवश्यकम्, जीवस्य ज्ञानम् आवश्यकम् इति न वक्तव्यम् इत्युच्यते। अतः सर्वत्रापि सूत्रेषु उत्तरत्र जीवब्रह्मणोः भेदः एव कथितो वर्तते। अतः अद्वैतिभिः किमुच्यते? यदि अथातो ब्रह्मजिज्ञासा इत्यत्र ब्रह्मशब्दस्य यदि जीवः इत्यर्थः स्वीक्रियते तर्हि जीवस्य ज्ञानार्थम् अस्माभिः विचारः करणीयः इत्यर्थो भवति। तत्कुतः जीवज्ञानेन अस्माकं किं प्रयोजनम् इति प्रश्ने तैरुच्यते नैव निर्गुणब्रह्मणः तथा जीवस्य ऐक्यम् उच्यते। तादृश ऐक्यकथनार्थम् इदानीं जीवस्य ज्ञानम् आवश्यकं भवति। तदर्थं ब्रह्मजिज्ञासा कर्तव्या इत्यत्र ब्रह्मणः जीवस्य जिज्ञासा इत्यपि वक्तुं शक्यते। अपि च जीवब्रह्मणोः ऐक्यमेव मोक्षप्रापकं भवति। एवञ्च ऐक्यार्थं जीवज्ञानम् आवश्यकं भवति। जीवः कः इति जीवस्य जिज्ञासां कर्तुं शक्यते इत्यादिकं न वक्तव्यम्। यतः जीवब्रह्मणोः ऐक्यज्ञानं कुत्रापि सूत्रे नोक्तम्। तदेव उच्यते सर्वत्रापि ओम नेतरोऽनुपपत्तेः ओम भेदव्यपदेशात् मुक्तोपसृप्यव्यपदेशात् ओम आकाशो अर्थान्तरत्वादिव्यपदेशात् इत्यादि सूत्रेषु व्याख्यायां जीवस्य तथा ब्रह्मणश्च भेद एव प्रतिपादितः, द्वैतत्वमेव प्रतिपादितं दृश्यते। अतः तत्र जीवब्रह्मणोः ऐक्यम् एव कथयितुम् अत्र अथातो ब्रह्मजिज्ञासा इत्यत्र निर्गुणब्रह्मणः जिज्ञासा इति वा अथवा जीवस्य जिज्ञासा इति वा न वक्तुं शक्यते इत्यर्थः। तत्र नेतरोऽनुपपत्तेः इत्यादि सूत्राणाम् अर्थः कः इति चेत् उत्तरत्र भाष्ये एव एतत् सर्वं निरूप्यते। अतः अत्र नात्र प्रपञ्चते इति अत्र उच्यते। यतः तत्र उच्यते व्यावहारिकभेदः परैरप्यङ्गीकृतः पारमार्थिकस्तु अभेदः भवति इति अद्वैतिरपि उच्यते इति चेत् तदानीं सूत्रं तत्र समागतं वर्तते। ओम नेतरोऽनुपपत्तेः ओम इति सूत्रं तत्र उपलब्धम्। एवं क्रमेण अस्य सूत्रस्य अर्थः कः इत्यादिकं पुनः उत्तरत्र भाष्ये एव स्फुटतया सूत्रार्थाः निरूपिताः सन्ति। तदानीमेव तज्ज्ञानं भवति। इदानीम् अत्र नोच्यते इति लिखितम्। अनन्तरं पुनः अत्र भाष्ये किमुच्यते इदानीम् एवञ्च ज्ञानञ्च इति सूत्रे ओम भेदमात्र साम्यलिंगाच्च इति सूत्रे मोक्षेऽपि तयोर्द्वैतनिरूपणाच्च अपि च न केवलं संसारे एव भेदः निरूप्यते जीवब्रह्मणोः मोक्षेऽपि तयोर्भेदः निरूपितो वर्तते। अतः
यत्र कुत्रापि अस्माभिः जीवब्रह्मणः ऐक्यं साध्यते तदर्थं विचारः करणीयः इत्यादिकं वक्तुं न शक्यते इति उक्तम्। अतः एवमुच्यते। एवं चेत् तत्र सात्मा तत्त्वमसि श्वेतकेतो इति वर्तते, अहं ब्रह्मास्मि इति वर्तते इत्यादि श्रुतिषु पुनः जीवब्रह्मणोः ऐक्यमेव प्रतिपाद्यते। एवञ्च ऐक्यं यद्वर्तते तत् श्रुतिप्रतिपन्नं वर्तते, श्रुतिसिद्धं वर्तते। अतः तादृशश्रुतिशुद्धं विषयं स्वीकृत्य तदर्थम् अत्र ब्रह्मजिज्ञासा कर्तव्या इत्यत्र जीवब्रह्मणोः ऐक्यम् इति अर्थः वा अथवा जीवस्य जिज्ञासा करणीया इति अर्थो वा अस्माभिः उपवर्ण्यते इति चेत् तदानीं भाष्ये उच्यते अहं ब्रह्मास्मि अथवा स आत्मा तत्त्वमसि श्वेतकेतो इत्यादि श्रुतीनाम् अपि न अद्वैते तात्पर्यं वर्तते, किन्तु जीवस्य तथा ब्रह्मणश्च भेदे एव तेषां तासां श्रुतीनां तात्पर्यं वर्तते। एवञ्च श्रुतीनां कुत्र तात्पर्यं वर्तते इति कथं ज्ञातुं शक्यते? भवद्भिः अद्वैते तात्पर्यम् इत्युच्यते, अस्माभिः द्वैते तात्पर्यम् उच्यते। कुत्र तात्पर्यं श्रुतीनाम् इत्यस्मिन्नस्ते का युक्तिर्वर्तते, किं प्रमाणं वर्तते इति चेत् कथं निर्णेतव्यः स तु विषयः इति प्रश्ने भाष्ये उक्तम् उपक्रमोपसंहार अभ्यासो पूर्वता फलम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इति वर्तते। एवञ्च श्रुतिवाक्यानाम् अर्थनिर्णयकाले एते पुनः शास्त्रतात्पर्यनिर्णायकानि इति एतानि अङ्गीकृतानि वर्तन्ते सर्वैः शास्त्रकारैः। उपक्रमः, उपसंहारः, अभ्यासः, अपूर्वता, फलम्, अर्थवादः, उपपत्तिः, एतत् सर्वं अस्याः श्रुतेः कुत्र भेदे तात्पर्यं वर्तते वा अभेदे तात्पर्यं वर्तते वा इत्यत्र तात्पर्यनिर्णये लिङ्गम् एतत् भवति, निर्णायकं भवति एते सर्वे इत्युच्यते। अतः एवञ्च एतानि षड्विधानि तात्पर्यलिङ्गानि यानि उपलब्धानि वर्तन्ते, स्मृतानि वर्तन्ते, तानि सर्वाण्यपि लिङ्गानि द्वैते एव विलोक्यन्ते। जीवब्रह्मणोः द्वैते एव तात्पर्यं तानि लिङ्गानि प्रतिपादयन्ति इति तत्र उक्तम्। अतः अत्र उच्यते तथा हि श्वेताश्वतराः द्वासुपर्णा इत्युपक्रमः, अन्यमेषम् इति उपसंहारः, तयोः अन्यो अनष्टन् अन्यम् ईशम् इति अभ्यासः। ईश्वर संबंधी भेदस्य शास्त्रं विना अप्राप्तेः अपूर्णता, वीतशोक इत्यादि फलम् अस्य महिमानम् इति अर्थवादः। अन्यो अनष्टन् इति उपपत्तिश्च इत्येवम् अन्यत्रापि एतानि मृग्यानि इति भाष्ये उक्तम्। एकमुदाहरणम् अत्र भाष्ये लिखितं वर्तते। किम् उदाहरणं लिखितम् अत्र एकं वाक्यं स्वीकृत्य कथं वा तात्पर्यनिर्णायकलिङ्गैः एकस्य वाक्यस्य तात्पर्यं कुत्र वर्तते इति निर्णेतुं शक्यते इति प्रश्ने तदुत्तरत्वेन अत्र एवं लिखितं वर्तते। इदानीम् एकं वा श्वेताश्वतर उपनिषदि एवं वर्तते। किं वर्तते वाक्यं?
द्वासु पर्णास युजास काया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वाद्वत्ति अनष्टन्नन्यो अभिटाकचीति इति श्वेताश्वर उपनिषदि अयं श्लोकः श्रूयते। अत्र द्वासु पर्णौ सयुजौ सखायौ समानं शरीराख्यं वृक्षं द्वौ सुपर्णौ इत्यस्य जीवपरमात्मानो द्वौ अपि शरीराख्यम् एकमेव वृक्षं समाश्रितौ इति उच्यते। अतः द्वासु पर्णास युजास काया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वादु अस्ति। जीवपरमात्मनोर्मध्ये अयं जीवः स्वादुफलम् अस्ति इत्यस्य स्वकीयकर्मफलं सः भुङ्क्ते। अनष्टन् अन्यः अभिचाकशीति इत्यस्य अनष्टन् कर्मफलम् अस्वीकुर्वन् अन्यः परमात्मा पुष्टो वर्तते इति अस्य श्लोकस्य तात्पर्यं वर्तते। अत्र अस्मिन् वाक्ये जीवब्रह्मणोः भेदः स्फुटतया प्रतिपादितो वर्तते। एतत् कथं ज्ञायते? इदं वाक्यं भेदं प्रतिपादयति इति कथं ज्ञायते इति चेत् तदानीम् एतदुक्तम्। उपक्रमोपसंहारो अभ्यासो पूर्वता फलम् अर्थवादोपपत्ति च लिंगं तात्पर्यनिर्णये इति एकस्य श्रुतिवाक्यस्य अस्मिन्नर्थे तात्पर्यम् इत्यस्मिन् विषये उपक्रमादयः तात्पर्यनिर्णायकाः भवन्ति इति उक्तम्। एवञ्च इदानीम् अत्र समन्वयः क्रियते। इदं वाक्यं वर्तते। द्वासु पर्णा इति श्वेताश्वरतो उपनिषदे इदं वाक्यं श्रूयते। अस्य भेदे तात्पर्यम् इति द्वैतिनः वदन्ति। एवञ्चेत् अत्र उपक्रमः कथं वर्तते? उपसंहारवाक्यं किम्? अनन्तरं फलं किम्? अभ्यासः कथं वर्तते? अर्थवादो नाम कः? उपपत्तिः कुत्र वर्तते? इत्यादिकम् अत्र उदाहरणरूपेण निदर्शनरूपेण एकस्याः श्रुतेः अर्थात् एकस्य श्रुतिवाक्यस्य अत्र उदाहरणं प्रदर्श्यते। अत्र भाष्ये एव लिखितं। तत्र उपक्रमः वर्तते। एतद्वाक्यं मध्ये वर्तते श्वेताश्वतरोपनिषदि। अस्य प्रकरणस्य आरम्भे पुनः एवम् उपक्रमः वर्तते। अन्यमेषं तत्र उपक्रमः कथं वर्तते? द्वासु पर्णा इति उपक्रमः कृतः। द्वासु पर्णा सयुजा सखाया इति उपक्रमः। अनन्तरम् उपक्रमे भेदः दृष्टः। उपसंहारकः अस्य प्रकरणस्य उपसंहारवाक्यं किं वर्तते इति चेत् अन्यमन्यमीशम् इति वर्तते। एवञ्च अन्यम् ईशम् इति तत्रापि भेद एव प्रतिपादितः। एवञ्च उपक्रमवाक्ये भेदो वर्तते, उपसंहारवाक्येपि भेदः एव वर्तते। अनन्तरं तयोरन्यो अनष्टन् अन्योन्यम् ईशम् इति पुनः अभ्यासः वाक्य अस्मिन्नेव प्रकरणे पुनः पुनः तयोरन्यः अनष्टन् अन्यः अन्यमीशम् इति बहुवारं बहूनि वाक्यानि श्रूयन्ते। तत्र तयोरन्यः इति एकं वाक्यम् एकत्र श्रूयते, अनष्टन् अन्यः इति वर्तते, अन्यमीशम् इति वर्तते। एवञ्च एतेषु वाक्येषु वारं वारम् अस्मिन्नेव प्रकरणे भेद एव प्रतिपादितः दृश्यते। अनन्तरम् उपक्रमोपसंहारः अभ्यासः इति अभूत्। अनन्तरं किं वर्तते? अभ्यासः अपूर्वता इति वर्तते। अपूर्वत्वम् आवश्यकम्। पूर्वं न निरूपितं स्यात्, अपूर्वत्वम् आवश्यकं। तदुच्यते। ईश्वर
ईश्वर संबंधी भेदस्य शास्त्रं विना अप्राप्तेः अपूर्वता अस्माभिः किमुक्तम् उपक्रमोपदि अत्र द्वासुपर्णासगिजासकाया इत्यत्र जीवब्रह्मणोः भेदः उच्यते इति उक्तम् अस्य विषयस्य अपूर्वत्वं वर्तते वा न वा इति प्रश्नः अपूर्वत्वं वर्तते कथम् अपूर्वत्वम् इति चेत् ईश्वर प्रत्यक्षेण सिद्धं वा जीवेश्वरयोः यः भेदः वर्तते स तु भेदः अस्माकं प्रत्यक्षेण सिद्धो वा नैव सिद्धः जीवस्तु प्रत्यक्षेण दृष्टः परन्तु परमात्मनः प्रत्यक्षो नास्ति एवञ्च जीवपरमात्मनः भेदः वर्तते इति अयं भेदः न प्रत्यक्षदृष्टः अनुमानेनापि न शक्यते अतः शब्देनैव तत् उच्यते अतः ईश्वरसम्बन्धिभेदस्य शास्त्रं विना अप्राप्तेः शास्त्रेणैव अस्माकम् ईश्वरस्य भेदः जीवे वर्तते जीवभेदः ईश्वरे वर्तते इति कथं ज्ञायते शास्त्रेणैव अतः अस्मिन् श्लोके यश्च भेदः निरूपितः जीवब्रह्मणोर्मध्ये भेदः निरूपितः वर्तते तस्मिन् विषये शास्त्रमेव प्रमाणं भवति एवञ्च शास्त्रं विना एतादृश भेदज्ञानम् अस्माकं न जायते अतः भेदविषयस्य अपूर्वत्वम् अत्र निश्चितम् पूर्वम् अन्येन केनापि प्रमाणेन न अस्माकं निश्चितं वर्तते अतः अस्य विषयस्य अपूर्वत्वमपि वर्तते एव इति उक्तम् अनन्तरं फलं किम् जीवब्रह्मणोः भेदः अस्मिन् श्लोके प्रतिपाद्यते इति उक्तं भवतुना अस्य अनेन ज्ञानेन अस्माकं किं फलं जीवब्रह्मणोर्भेदज्ञानम् इति अनेन वाक्येन अस्माकं भवति तज्ज्ञानेन किं फलं भवति किमपि फलम् उक्तं वा इति चेत् अत्रैव प्रकरणे उक्तं वीतशोकः इत्यादि फलम् उक्तम् यः भेदं जानाति सः वीतशोको भवति इति वीतशोकत्वं फलत्वेन अत्र लिखितं वर्तते अपि च अस्य महिमानम् इति अर्थवादः अर्थवादोऽपि वर्तते अर्थवादः कः इति चेत् अर्थवादो नाम कः अर्थवादो नाम प्राशस्त्यनिन्दा अन्यतरपरवाक्यम् अर्थवादः इति मीमांसायाम् उक्तम् यस्मिन् वाक्ये साक्षात् न यस्मिन् वाक्ये लक्षणया प्राशस्त्यं बोध्यते अथवा निन्दा बोध्यते तद्वाक्यम् अर्थवादवाक्यम् इति ब्रूमः तद्वाक्यम् अर्थवादवाक्यं भवति इति तत्र उक्तं प्राशस्त्य निन्दा अन्यतरपरवाक्यम् अर्थवादः इति तत्र उदाहरणं दत्तं वर्तते मीमांसाशास्त्रे वायुर्वैक्षेपिष्टा देवता इति वर्तते वायव्यं श्वेतम् आलभेदभूतिकामः इति पूर्वं वायुसम्बन्धयागः विहितः वायव्यं श्वेतम् आलभेदभूतिकामः यः भूतिम् इच्छति विपुलम् ऐश्वर्यं यः इच्छति सः वायुसम्बद्धयागं सः आचरेत् इति उच्यते अनन्तरम् आलस्यवशात् अयं पुरुषः अस्मिन्यागे प्रवृत्तिं न कृतवान् तदानीं किम् अर्थवादवाक्यं भवति वायुर्वैक्षेपिष्टा देवता इति वाक्यम् अर्थवादवाक्यं भवति यतः इदं वाक्यं किमुच्यते वायुः शीघ्रफलं ददाति शीघ्रफलदायी देवः वायुः इति इदं वाक्यं वदति एवञ्च वायोः प्राशस्त्यम् उच्यते अत्र न केवलं वायोः
ವಾಯು ಸಂಬದ್ಧಂ ಯತ್ ಕರ್ಮ ವರ್ತತೆ ಯಾಗಾಖ್ಯಂ ಕರ್ಮ ವರ್ತತೆ ತತ್ ಕರ್ಮ ಪ್ರಶಸ್ತಂ ಇತಿ ಅತ್ರ ಉಚ್ಯತೆ. ಏವಂಚ ವಾಯುದೇವ ಸಂಬದ್ಧ ಯಾಗ ವಿಷಯೇ ವಾಯುದೇವ ಸಂಬದ್ಧ ಯಾಗಾಖ್ಯಂ ಕರ್ಮ ಪ್ರಶಸ್ತಂ ಇತಿ ಪ್ರಾಶಸ್ತ್ಯಂ ಅತ್ರ ಲಕ್ಷಣಯ ಬೋಧ್ಯತೆ. ಅತಃ ಇದಂ ವಾಕ್ಯಂ ಅರ್ಥವಾದಃ ಇತ್ಯುಚ್ಯತೆ. एवञ्च प्राशस्त्यस्य अथवा निन्दा इति वर्तते. तयोरन्यतरपरिपाकं वाक्यम् अर्थवादः भवति. अतः अत्रापि एतदुच्यते अस्य महिमानम् इति अस्य महत्त्वम् अपि उच्यते, प्राशस्त्यम् उच्यते. अतः अत्र उपक्रमः, उपसंहारः, अभ्यासः, अपूर्वता, फलम्, अर्थवादः इति एतत् सर्वम् अनन्तरम् अन्यदवशिष्टं वर्तते उपपत्तिः इति वर्तते. उपपत्तिर्नाम युक्तिः इत्यर्थः. एवञ्च भेदविषये उपपत्तिरपि वर्तते इति अत्र प्रदर्श्यते. अन्यो अनष्टन् इति उपपत्तिश्च इति अत्र लिखितम्. अर्थात् अस्मिन्नेव श्लोके द्वासु पर्णौ सयुजो सासु पर्णा सयुजा सखाया द्वासु पर्णा सयुजा सखाया इति रूपं भवति वेदे. लौकिकसंस्कृते द्वौ सुपर्णौ सयुजौ सखायौ इत्यर्थः. अतः वेदे एवं प्रयोगः भवति. द्वासु पर्णा सयुजा सखाया समानं वृक्षं परिषस्व जाते तयोरन्यः पिप्पलं स्वादु अत्ति इति वर्तते. तयोरन्यः जीवब्रह्मणोर्मध्ये कश्चित् स्वकीयकर्मफलम् अश्नाति. तयोरन्यः पिप्पलं स्वादु पिप्पलम् अत्ति इत्यस्य पूर्वतनं यत् प्रारब्धं कर्म वर्तते तत् प्रारब्धं कर्म अनुभवति जीवः इति उच्यते. अनश्नन् अन्यो अभिचाकशीति इति वर्तते. अन्यः पक्षी वर्तते सतु पक्षी फलं न खादति इति वक्तुम् अत्र एवं शब्दप्रयोगः कृतः. अनश्नन् अन्यः, एकः पक्षी अश्नाति, अन्यः पक्षी न अश्नाति, अनश्नन् इति उक्तम्. न एतावता अस्माकं कार्यसिद्धिः, परन्तु अयं शब्दः श्रुतौ तत्र श्रूयते. अनश्नन् अन्यो इति वर्तते. एतस्मात् पक्षिणः सकाशात् अन्यः भवति इति भेदः सुस्पष्टतया जीवब्रह्मणोर्मध्ये कथितो वर्तते. अतः अत्र एवञ्च युक्तिरपि वर्तते. अन्यशब्दप्रयोगः कृतः इति अत्र युक्तिः वर्तते. एवञ्च तात्पर्यनिर्णायकलिङ्गानि इति यानि सन्ति तेभ्यः सर्वेभ्यः अस्याः श्रुतेः अर्थात् अस्य श्रुतिवाक्यस्य भेदे तात्पर्यं वर्तते इति निश्चेतुं शक्यते. अतः शास्त्राणां भेदविषये एव तात्पर्यं वर्तते. अतः जीवब्रह्मणोर्भेद एव अङ्गीकृतो वर्तते. तस्मिन्नेव विषये शास्त्रनिर्णयो वर्तते. अतः अथातो ब्रह्मजिज्ञासा इत्यत्र जीवब्रह्मणोः ऐक्यं निरूप्यते इति वा अथवा तदर्थम् ऐक्यज्ञानार्थं जीवस्य जिज्ञासा करणीया इत्यर्थम् उपवर्णयितुं न शक्यते. सर्वत्र श्रुतीनां भेदे तात्पर्यं वर्तते. अपि च एतानि ब्रह्मसूत्राण्यपि सर्वाण्यपि एतानि ब्रह्मसूत्राणि भेदमेव उद्घोषयन्ति. अतः ऐक्ये किमपि तात्पर्यं नास्ति. यदि तात्पर्यमेव नास्ति श्रुतीनाम् ऐक्ये, एवञ्च इदं ब्रह्मसूत्रं कुतो वा जीवस्य जिज्ञासां वदति. अतः बृहन्तोऽस्मिन् गुणाः इति ब्रह्म
इति सकलगुणपरिपूर्णत्वं ब्रह्मणः लक्षणं भवति सकलगुणपरिपूर्णं कः भवति परिपूर्णः साक्षात् विष्णुः भवति तस्यैव जिज्ञासा अर्थात् तस्यैव विचारः करणीयः इति सूत्रार्थसम्पन्नः इत्युच्यते अत्र एवञ्च अभ्यासः अनन्तरम् अन्यो अनष्टन् इति उपपत्तिश्च इत्येवम् अन्यत्रापि एतानि मृग्यानि एतदुच्यते एकस्मिन् विषये अस्माभिः एतत् सर्वं प्रदर्शितं वर्तते अन्यत्रापि एवमेव भवद्भिः उपक्रमवाक्यं किम् उपसंहारवाक्यं किम् अभ्यासो नाम कः अत्र अभ्यासः वर्तते वा न वा इत्यादिकम् एवमेव भवद्भिः मृग्याणि इति अत्र लिखितं वर्तते ननु फलवति अज्ञाते अर्थे शास्त्रतात्पर्यात् तादृशम् अद्वैतं तस्य गोचरः वैकल्यात् ज्ञातत्वाच्च द्वैतं न तद्गोचरः किन्तु अनुद्यमानमेव तत् इति चेत् मैवम् इति पुनः शङ्कां विदाय तस्य खण्डनमपि क्रियते हरये नमः आगामिन्यां कक्षायां विचारं कुर्मः